Hi, I am Yashvi Vijay Sarathi. I am going to recite Venkatesha Stotram. Venkatesha Stotram. Venkatesho Vasudeva Pratyumnomida Vikramaha. Sankarsano Niruddhasya Shesha Tripadirevacha. Janardana Patmanabho Venkatasarvasinaha. Srishtikarta Jahannatho Madhavo Bhaktavaksala. गोविंदो गोपदे कृष्ण केशवो गरुडध्वजः वराहो वामनः शैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्रधारः पुरातनः रमानाथो महीभर्ता पूधरः पुरुषोत्तमः सोलपुत्र प्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रस्य भवबन्धैकमोचकः भूतावासो गिरिवासो श्रीनिवासः श्रियःपतिः अच्युतानन्द गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतम् समस्तदेव कवचं सर्वदेवशिखामणिः इतीतं कीर्तितं यस्य विष्णुरमिततेजसः त्रिकाले यः पठेत् नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्वपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् पत्तो मुच्येत बन्धनात् यत्यदिष्टतमं लोके तत्तत् प्राप्नोति संशयः ऐश्वर्यं राजसंहानं भक्तिमुक्तिबलप्रदं विष्णुर्लोकैकशोभानं सर्वदुःखैकनाशनं सर्वैश्वर्यप्रदं नृणां सर्वमङ्गलकारकम् मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणी तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थाय प्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः. Thank you.